हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः सप्तचत्वारिंशत्तमं दिनम्। अग्रे इतोपि एकाम् अन्तिमां प्रक्रियां वयं पश्यामः। अत्र ऋत्वविधाने अन्तिमं सूत्रमेकमस्ति कानाम्रेडिते। तत्र इयं प्रक्रिया भवति। कान् स्कान् इति शब्दरूपस्य सिद्धिः कथं भवति इति अनया प्रक्रियया पश्यामः। तत्र कान् इति यत्र द्विरुक्तं भवति तत्र विकल्पेन अथवा तत्र इयं प्रक्रिया भवितुम् अर्हति। अत्र द्विरुक्तम् इति नाम वस्तुतः वयं लोकभाषया अपि वयं वदामः। क्वचित् केषाञ्चन शब्दानां द्विर्वचनं वयं कुर्मः। यथा भवान् कुत्र कुत्र गच्छति, तत्र कुत्र कुत्र इति द्विवृत्तिः। पुनः पुनः एकमेव पदं पुनः पुनः उच्यते। भवान् कुत्र कुत्र गच्छति, आपणे किं किम् अस्ति, बालकः किं किं खादति, तत्र किं किं कुत्र कुत्र, तत् सर्वं द्विरुक्तिः इति उच्यते। द्विरुक्तिः इत्युक्ते द्विवारम् उक्तमस्ति। तथा कान् इति कान् शब्दं वयं जानीमः। किं शब्दस्य पुंलिङ्गे द्वितीया बहुवचनान्तं रूपं कान्। अतः यदि तस्य शब्दस्य द्विरुक्तिः भवति तत्र काचित् विशिष्टा प्रक्रिया अस्ति, सा एव इयम्। अतः उदाहरणं बालकः कान् पश्यति, बाय् सीस् हूम् इन् मल्टिपल्, रैट्। बालकः कान् पश्यति तथा वदामः चेत् तत्र कान् इति द्विरुक्तिः भवति। तत्र इयं प्रक्रिया भवितुम् अर्हति। अत्र कथं भवति, अत्र कानाम्रेडिते इति सूत्रं। तेन एतादृशस्थले कान् इत्यत्र विद्यमानस्य नकारस्य ऋत्वं भवति। पुनः तत्र आम्रेडित इत्येतत् संज्ञा वर्तते। अतः एकं संज्ञासूत्रमपि भवति, तस्य परमाम्रेडितम् इति। एतत् संज्ञासूत्रं कानाम्रेडिते इत्येतत् ऋत्वविधायकं सूत्रं। ततः परं प्रक्रियां वयं जानीमः। यथा अनुनासिकः क्वचित् भवति, अनुस्वारः क्वचित् भवति। ततः परं करवसानयो विसर्जनीयः इत्यनेन विसर्गादेशः। ततः परम् अत्र सम्पुंकाणां स्ववक्तव्यः इति एकं वार्तिकम् अस्माभिः पूर्वं पठितं। तेन सम्पुंकान्, तत्र कान् इत्येतत् अत्र कान् शब्दः एव। अतः कान् शब्दप्रयोगे अपि सकारः नित्यं भवति, अथवा सकारः भवति, सकारः नित्यं भवति। अतः अत्र विसर्गस्य सकारादेशः भवति। अस्तु, अत्र इयमेव प्रक्रिया। अतः क्रमशः वयम् एतत् सूत्रद्वयं पठामः। कानाम्रेडिते, ततः परं तस्य परमाम्रेडितम्। अस्तु, अत्र कानाम्रेडिते, अत्र कान् पुनः आम्रेडिते। अत्र कान् इत्येतत् पुनः षष्ठी एकवचनान्तं रूपम्। अत्रापि विभक्तिः न दृश्यते, अतः लुप्तविभक्त्यन्तं पदमेतत्। पुनः आम्रेडिते, एतत् सप्तमी एकवचनान्तं रूपम्। अत्र पश्यामः चेत् कान् नाम कान् शब्दस्य इति अर्थः। इत्युक्ते अत्र किं शब्दस्य पुंलिङ्गे द्वितीया बहुवचनान्तं रूपं यदस्ति कान्, तस्य एव विषये एतत् सूत्रं प्रवर्तते, अन्यत्र न। अग्रे आम्रेडिते इत्यत्र आम्रेडिते परे इति अर्थः। अतः किं नाम आम्रेडितम् इत्येतत्, तत्र तस्य परमाम्रेडितम् इति सूत्रं। तेन आम्रेडितसंज्ञा ज्ञायते। ततः परं वयम् एकवारं तस्य परमाम्रेडितम् एतत् सूत्रं पठामः। ततः परं पुनः एतत् सूत्रम् आगच्छामः। अत्र प्रथमम् आम्रेडितसंज्ञासूत्रं पठामः। तत्र तस्य परमाम्रेडितम् इति सूत्रम्। अत्र तस्य परम् आम्रेडितम्।
अत्र तस्य इति षष्ठी एकवचनान्तं रूपं परं प्रथमा एकवचनान्तम् आम्रेडितम् इत्येतत् पुनः प्रथमा एकवचनान्तं रूपम्। अत्र किम् उच्यते? तस्य कस्य अत्र द्वित्वप्रकरणे एतत् सूत्रमस्ति, अतः प्रसङ्गः अत्र द्वित्वप्रसङ्गः अत्र वर्तते, अतः तस्य इत्यनेन ज्ञायते द्विरुक्तस्य इति ज्ञायते। अतः अत्र सर्वस्य द्वे इत्येतत् एतस्मात् पूर्वं विद्यमानं सूत्रं, सर्वस्य द्वे इति सूत्रं, तस्मात् परं तस्य परमाम्रेडितम् इति उच्यते। अतः सर्वस्य द्वे सर्वस्य इतः परं यद्यद् उच्यते तस्य द्विरुक्तिः भवति इति उच्यते सर्वस्य द्वे इत्यनेन। पुनः अग्रिमं सूत्रं तस्य परमाम्रेडितम् इत्यनेन तस्य इत्यनेन द्विरुक्तस्य इति अर्थः भवति। अतः तस्य इत्यत्र द्विरुक्तस्य इति अर्थः स्वीकरणीयः। ततः परं परम् इति शब्दः परं शब्दरूपम् इति परं शब्दरूपं नाम द्वितीयः शब्दः अथवा द्विरुक्तस्य परं शब्दः नाम परः शब्दः इत्युक्ते द्विरुक्ते शब्दरूप द्वौ शब्दौ भवतः, यत्र कान् कान् किं किं कुत्र कुत्र इति वदामः तत्र द्विरुक्तिः अस्ति। द्विरुक्ते सर्वदा पदद्वयं भवति, तत्र द्वितीयः शब्दः इति अर्थः परम् इति शब्देन। अतः आम्रेडितम् इति संज्ञा, अत्र द्वितीयः शब्दः यः भवति द्विरुक्ते तस्य द्वितीयस्य शब्दस्य आम्रेडितम् इति संज्ञा भवति। उदाहरणं पश्यामः। अत्र के आगमिष्यन्ति, अत्र के आगमिष्यन्ति तत्र द्विरुक्तिः अस्ति के। अत्र यद् द्वितीयं पदम् अस्ति के तद् आम्रेडितम् इति संज्ञया ज्ञायते। पुनः कान् कान् पश्यति, तत्रापि कान् इति यद् द्वितीयं पदम् अस्ति तस्य आम्रेडितसंज्ञा भवति। पुनः बालः श्रुत्वा श्रुत्वा वदति, अत्रापि श्रुत्वा एतद् आम्रेडितं भवति, द्वितीयं श्रुत्वा। अग्रे आपणे किं किम् अस्ति, अत्रापि द्वितीयः शब्दः किं तद् आम्रेडितं भवति। अत्र पश्यामः चेत् एतानि वाक्यानि अस्माभिः किं सारल्येन अस्माभिः सम्भाषणे प्रयुज्यन्ते खलु। के आगमिष्यन्ति, कान् कान् पश्यति, बाल श्रुत्वा श्रुत्वा वदति बालः, आपणे किं किम् अस्ति। These are very common sentences, but maybe this where we know this is called as आम्रेडितम्। अस्तु, इदानीं ज्ञातम् अत्र आम्रेडितं संज्ञा कस्य भवति इति ज्ञातम्। इदानीम् अग्रे पुनः पूर्वतनसूत्रं गच्छामः। तत्र कान् आम्रेडिते इत्यत्र कान् शब्दस्य आम्रेडिते परे ऋत्वं भवति इति सूत्रस्य अर्थः। सरलः अर्थः, यथा नृन्पे इत्यत्र नृन् शब्दस्य पकारे परे ऋत्वं भवति, तथा कान् आम्रेडिते इत्यत्र कान् शब्दस्य आम्रेडिते परे ऋत्वं भवति। पुनः कस्य ऋत्वं? नकारस्य। कथं? तत्र नश्चव्यप्रशान इत्यस्मात् नकारः नः इति अनुवर्तते। अत्र इदानीं प्रक्रियां पश्यामः। इदानीं कान् कान् इति यदि स्थितिः भवति, यदि तत्र संहिता भवति, तत्र द्वितीयः कान् शब्दः यः अस्ति सः शब्दः आम्रेडितं भवति, आम्रेडितः भवति। तस्मात् पूर्वं कान् शब्दः अस्ति, अतः कान् शब्दः यत्र आम्रेडिते इत्युक्ते कान् शब्दः तस्मात् परं यत्र आम्रेडितं पदं भवति तर्हि पूर्वतन कान् शब्दस्य ऋत्वं भवति। अतः नकारस्य स्थाने रु इति भवति,कारु कान् इति स्थितिः। पुनः ततः परम् अन्ते कान्स् कान् इति रूपसिद्धिः। अत्र एकमेव रूपम् अनेन सूत्रेण पुनः। So this sutram is only for this particular form, nothing else. No, it's not for any other words or forms. It's just for kan kan. What's the final form? अत्र अन्तिमं प्रक्रियां पश्यामः चेत् तत्र कारु कान् इति स्थितिः। ततः एकत्र अनुनासिकः भवति, अपरत्र अनुस्वारः भवति। पुनः खरवसानियो विसर्जनीयः इत्यनेन
ऋ इत्यस्य विसर्गादेशः भवति। पुनः विसर्गस्य इदानीं अत्र पश्यामः चेत् यदि विसर्गसन्धिं वयं पश्यामः तत्र यत्र विसर्गः ततः परं कवर्गीयः वर्णः कश्चन भवति चेत् तर्हि विसर्गस्य स्थाने विसर्गः वा नो चेत् जिह्वामूलीयः वा भवति। एतद् वयं पूर्वतनसूत्रे वयं दृष्टवन्तः। कुपोः कफौ च इत्यत्र यत्र विसर्गः तस्मात् परं कुवर्णः वा पुवर्णः वा भवति तर्हि कफौ भवतः विकल्पेन इति अस्माभिः दृष्टम्। परन्तु अत्र विकल्पेन विसर्गः वा जिह्वामूल्यः वा न भवेत् इति कारणेन तत्र एतद् वार्तिकं भवति। सं पुं कानां सो वक्तव्यः। अत्र सं शब्दस्य पुं शब्दस्य कान् शब्दस्य च सकारः भवति। अतः यद्यपि तत्र भिन्नं विसर्गविधायकसूत्रं विसर्गसन्धिसूत्रं भवति तथापि सं शब्दस्य पुं शब्दस्य च कान् शब्दस्य च सकारः एव सर्वदा भवति इति अनेन वार्तिकेन ज्ञायते। अतः अत्र कान् शब्दः अस्ति। अतः ततः पूर्वं विद्यमानस्य विसर्गस्य स्थाने सकारः नित्यं भवति। अतः कास् कास् कान् कान्स् कान् इति रूपद्वयं भवति। एकवारं मूलपाठं पश्यामः एतावत्पर्यन्तं किम् अभवत् इति। अत्र खरवसानीयविसर्जनीयः इत्यस्य पाठः समाप्तः। संस्कर्ता इत्यावत्पर्यन्तं वयं दृष्टवन्तः। इदानीं पुमः खय्यं परे। अत्र अं परे कै वर्णे परे पुं शब्दस्य रुः भवति। अत्र तथा अर्थः भवति। अं परे कै पुमः रुः। पुनः रूपद्वयं पुस्कोकिलः पुंस्कोकिलः इति रूपद्वयं। पुनः नश्चव्यप्रशान् अत्र अं परे छवि इत्युक्ते चौ वर्णे परे नान्तस्य नकारान्तस्य पदस्य रुः भवति। सरलः अर्थः इति मन्ये। अनन्तरं न तु प्रशान् शब्दस्य प्रशान् शब्दं विहाय अन्यत्र अं परे छ वर्णे परे नकारान्तस्य पदस्य ऋत्वं भवति। छ वर्णः ततः परम् अं वर्णः। छ वर्णात् पूर्वं नकारः पदान्ते यत्र भवति तत्र ऋत्वं भवति। अग्रे विसर्जनीयस्य सः अत्र खरि इत्यस्य अनुवर्तनं भवति। अतः अत्र व्याख्या इयमेव वर्तते। खरि इत्येव तत्र व्याख्या। अत्र खरि परे विसर्गस्य सकारादेशः भवति। अत्र खर् वर्णः अत्र चक्रिंस्रायस्व इत्यत्र तकारः खर् वर्णः अस्ति। ततः पूर्वं विसर्गः विसर्गस्य स्थाने सकारादेशः। अतः चक्रिंस्रायस्व एतद् रूपद्वयं भवति। पुनः अप्रशान् इति किम्? अत्र अप्रशान् इति कुत्र अस्ति? पूर्वतनसूत्रे अस्ति। तत्र उदाहरणं किं? प्रशान् तनोति इत्यत्र प्रशान् तनोति तत्र नकारः पदान्ते अस्ति। ततः परं यद्यपि खर्वर्णः अस्ति तथापि तत्र खर्वर्णः न यद्यपि तत्र छवर्णः अस्ति तथापि तत्र नकारस्य ऋत्वं न भवति। अतः प्रशान् तनोति इत्येव रूपं। पुनः पदस्य इति किम्? इत्युक्ते हन्ति इत्यत्र नकारः पदमध्ये अस्ति, पदान्ते नास्ति। अतः तत्र ऋत्वं न भवति इति उदाहरणम्। वस्तुतः एतद् पूर्वतनसूत्रस्य व्याख्या भवेत् अत्र स्यात्, परन्तु अत्र दत्तमस्ति। अग्रे नृन् पे इत्यत्र नृन् इत्यस्य रुः वा पे। अत्र नृन् इत्यस्य शब्दस्य रु भवति विकल्पेन पे पकारे परे इति अर्थः। अनन्तरं कुप्पोः कफौ च इत्यत्र कवर्गे पवर्गे च विसर्गस्य कफौ स्तः इति सरलमेव अस्ति इति मन्ये। यत्र कवर्गः वा क्षम्यतां, यत्र कवर्गः अथवा पवर्गः विसर्गात् परं भवति तर्हि विसर्गस्य जिह्वामूलीयः वा उपध्मानीयः वा यथास्थानं भवेत् इति उच्यते। पुनः चाद् विसर्गः अत्र चकारात्
विसर्गः अपि भवति इति उच्यते। अत्र पूर्वम् अस्माभिः दृष्टं च इत्यनेन विकल्पेन कफो भवति इति ज्ञातं। कथं च विसर्गः इत्यनेन चकारात् तत्र विकल्पेन विसर्गः भवति इति ज्ञायते। अतः अयं नियमः वैकल्पिकः। अत्र रूपचतुष्टयं तत्र भवति, तद् वयं दृष्टवन्तः। अग्रे नृन् पाहि इत्यपि भवति। किमर्थम्? अत्र एतावत् पर्यन्तं यद् वयं दृष्टवन्तः पूर्वतं नश्चव्यप्रशान् इत्यावत् पर्यन्तं दृष्टं, तावत् पर्यन्तं तत्र नित्यं भवति। परन्तु नृन् पे इत्यत्र क्षम्यतां, तावत् नित्यं भवति। अत्र नृन् पे इत्यत्र विकल्पेन एव भवति। अत्र नृन् पे इत्येतत् नित्यकार्यं नास्ति। अत्र पश्यामः चेत् अत्र नश्चव्यप्रशान् एतत् नित्यं भवति। तत्र सर्वत्र ऋत्वं नित्यं भवति। नृन् पे इत्यत्र विकल्पेन भवति, अतः एव नृन् पाहि इत्यपि रूपं भवति। अतः एतानि चत्वारि एव रूपाणि भवन्ति इति न, पञ्चममपि रूपं भवति, नृन् पाहि इत्यपि भवति। अग्रिमं सूत्रं तस्य परमाम्रेडितम् इति दृष्टवन्तः। एतत् आम्रेडितसंज्ञाविधायकं सूत्रम्। अतः द्विरुक्तस्य परमाम्रेडितं, क्षम्यतां, परम् आम्रेडितं स्यात्। अत्र द्विरुक्ते यत् द्वितीयं भवति तद् आम्रेडितम् इति संज्ञया ज्ञायते इति अर्थः। अग्रे कानाम्रेडिते इत्यत्र कान् शब्दस्य नकारस्य, कान् नकारस्य रुः स्यात् आम्रेडिते परे। उदाहरणं कांस्कान् रूपद्वयं तत्रापि। तत्र जिह्वामूलीयः उपद्मानीयः अस्ति खलु महोदय, अत्र क प वर्णः नास्ति वा? ओके, क वर्गः अपि भवितुमर्हति वा? क वर्गः प वर्गः इति सम्पूर्णं वर्गमेव। क ख ग घ वस्तुतः सम्पूर्ण केवलं क प नास्ति वा? न न न, ककारः ककारः गकारः घकारः, परन्तु तत्र मृदुव्यञ्जनानां भिन्नं सूत्रमस्ति, अतः ते वर्णाः वर्जिताः भवन्ति। सो even though in Kuppuoho there are 5 letters included, the Mriduvyanjanas 3 will be excluded with another sutram. So only 2 will remain here. Only ka, kha, pa, pha. Kevalam ka, pa. Yeah. So अनेन अत्र हल् सन्धि प्रकरणे मुख्यानि सर्वाणि सूत्राणि अपि समाप्तानि। इतोपि सूत्रद्वयम् अस्ति अस्माकं पाठ्यक्रमे हल् सन्धि प्रकरणे, छे च पदान्ताद् वा इति सूत्रद्वयम्। परन्तु एतत् सूत्रद्वयं त्रिपाद्यां नास्ति। एतद् सपाद सप्ताध्याय्याम् एतत् सूत्रद्वयम् अस्ति, छे च पदान्ताद् वा। अतः तत्र क्रमः प्रथमम् एतत् सूत्रद्वयस्य कार्यं कृत्वा ततः परं तत्र त्रिपाद्याः कार्यं भवति इति ज्ञेयम्। अत्र त्रिपाद्यायां क्रमशः सूत्राणि पठनीयानि अथवा क्रमशः तेषां कार्याणि भवन्ति इत्यनेन तत्र आवलिः अस्ति। परन्तु एतत् सूत्रद्वयं तु सपादसप्ताध्याय्याम् अस्ति इति कारणेन मया अत्र न लिखितम्। वस्तुतः तस्य सूत्रद्वयस्य कार्यं एतेभ्यः सूत्रेभ्यः पूर्वं भवति इति ज्ञातव्यम्। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।